नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सुरेशश्चरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। तत्र त्रयोविंशतितमः श्लोकः 23 श्लोकसङ्ख्या। अधुना नाम कथमं नाम प्रचलति इत्युक्ते 85तमः नामः 85th नेम 85तमः नामः सुरेशः इति। गतचर्चायाम् आत्मवान् इति विषये चर्चितमासीत्। कृतज्ञः कृतं जानाति इति कृतज्ञः कृतिः आकृतिः यत्किमपि कृतिः अस्ति जो तथा कृतं जानाति कृत विषयः कृतिः तदेव कृतिः आत्मवान् इति विषये चर्चितमासीत्। तदेव आत्मवान् इत्युक्ते स्वाधीने स्वयमेव अस्ति, किमपि पराधीनं नास्ति, पराधीनता नहीं है, स्वाधीनता। तर्हि तस्य वचने स्वाधीनं स्वयमेव आत्मा एव करोति, अन्यः न करोति, अन्यप्रभावेण सः किमपि न करोति, अन्यप्रभावेण सः किमपि न जानाति, अन्यप्रभावेण किमपि न पश्यति। यथा संजयः श्रीकृष्णानुग्रहेण दिव्यदृष्टिं प्राप्तवान् इति श्रूयते। तर्हि संजयः कृष्ण सहायेन संजयः पश्यति स्वयमेव। तत्र तस्मिन् कार्ये आत्मवत् किम् अस्ति? तर्हि कृष्णवत् अस्ति, कृष्णवत् अस्ति, कृष्णवान् अस्ति सः संजयः, तर्हि तत् कार्यं करोति। तर्हि आत्मवान् इत्युक्ते दीनः एव भवति इत्यादि चर्चितमासीत्। पुनः अद्य सुरेशः इति विषये किं चिन्तनं मनसि आगच्छति इति पश्यामः। सुराणाम् ईशः, सुराणाम् अर्थात देवानाम् ईशः, देवताओं के ईश, सुरेशः इति सामान्यार्थः। पुनः एतन्नाम तु अहं तु प्रसिद्धरूपेण अहं श्रुतवान्, सुरेश इति नाम बहुभ्यः जनेभ्यः प्रयच्छन्ति। तर्हि सुराणाम् ईशः सुरेशः, देवताओं के ईश्वर सुरेशः। तर्हि सूपपदो वा रा धातुः शोभनदातॄणाम् ईशः सुरेशः इति। इत्युक्ते सुर इति शब्दस्य कः अर्थः? सु उपपदो सूपपदो, सु नामक उपपदः तत्र सुनेत्रम् इति उच्यते खलु, तथैव सुनेत्रं, सुचक्षुः, सुकर्णः अथवा एवं शब्दाः कुत्रापि प्रसिद्धशब्दाः सन्ति वा सु इति शब्देन, सु इति उपपदेन? सुराज्यं, सुभाषितं, सुभाषितं, पुनः सुभाषितं शुभस्य कृते भवति। सुगमं, सुप्रभातं, सुलोचनं एवमेव तत्र सु शब्दस्य एवं प्रयोगः अस्ति, सुरेशः। पुनः तथैव सुर इति शब्दस्यापि सुर र इति तत्र रा धातुः इति अत्र अस्ति। रा धातुः इत्युक्ते शोभनं ददाति इति, अथवा सु इत्युक्ते उत्तमं, रा धातुः
तस्य अर्थः कः? रा इत्युक्ते ददाति इति, रा इत्युक्ते आनयति, ले आना इति। यथा तेलुगु भाषायां रा रा इत्युक्ते आगच्छतु आगच्छतु इति भवति। इत्युक्ते सु रा, सुराः इत्युक्ते शुभम् आनयन्ति अथवा शुभं प्रयच्छन्ति इति सुराः। एवम् अर्थः अस्ति। सम्यक् अस्ति खलु सुरशब्दस्य अर्थः? रादाने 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 इति धातोः, रादाने। सत्यम्। तर्हि सु प्रयच्छन्ति इति सुराः, शुभं प्रयच्छन्ति इति सुराः इति। तर्हि शोभनदातॄणाम् ईशः सुरेशः, शोभन देने वालों के ईश्वर, तर्हि सुरेशः। आर्तानाम् आर्तिहरणत्वात् शरणम् इति अग्रिमम्। तर्हि सुरेशः इति विषये, तर्हि शोभनं के प्रयच्छन्ति? सु रा धातोः लट्लकारे किं रूपं भवति? लट्लकारे प्रथम राति, बहुवचने रान्ति। सत्यम्। दादिगणस्य के शुभम रान्ति? कौन लोग शुभ को ले आते हैं? के शुभम रान्ति? देवताः खलु। तर्हि देवता इति शब्दः तु भवतु। तर्हि शुभम नाम किम् इति एकवारं पश्यामः। शुभम नाम किम्? कस्य कृते वयं शुभम इति वदामः? किसके लिए हम शुभ बोलते हैं? मङ्गलस्य कृते। मङ्गल भवति खलु, मङ्गलस्य कृते। तदेव किमस्ति? शुभम् इति शब्दस्य अर्थः अस्ति दीप्तिहिंसनयोः इति अस्ति। दीप्तिहिंसनयोः अथवा दीप्तौ इति अस्ति। दीप्तौ मङ्गलम् इति अपि अर्थः अस्ति। पुनः शुभः इति क्षेमशाली इत्यपि एवम् अर्थः दत्तः अस्ति। किमस्ति? प्राञ्चस्तुवादौ च शुभशम्भु भासन हिंसनयोरिति पठन्ति। अस्तु, शुभम् इत्युक्ते मङ्गलम् इति। तत्र मङ्गलं श्रेष्ठम् अथवा तर्हि मङ्गलं किमस्ति? यत् अस्माकं कृते सन्तोषं ददाति तत् शुभम् इति चिन्तयितुं शक्नुमः खलु, सरलरीत्या। यदस्मभ्यं सन्तोषं ददाति, केवलं सन्तोषम् इत्युक्ते क्षणिकं सन्तोषं न, क्षणिकं सन्तोषमपि किञ्चित् ददाति, किन्तु तस्मिन् क्षणे तत् शुभम् इत्युक्ते शुभाभासः, शुभम् इति आभासः भवति इति वक्तव्यम्। ये पदार्थाः शुभपदार्थाः सन्ति ते सर्वदा शुभपदार्थाः, तत्र तेषां शुभत्वं भवेयुः, शुभम् इति उच्यते चेत्। तादृशं किमस्ति? तादृशं तत्र आरोग्यं शुभम् अस्ति। श्रीनिधि महोदयः, आरोग्यं शुभम् अस्ति। पुनः एवं शुभं किं किम् अस्ति? आरोग्यं, धनम् अशुभं भवति वा? नास्ति, तदपि शुभमेव अस्ति। किन्तु धनस्य व्ययः यदा मम कोशे 1,00,000 रूप्यकं प्राप्तमस्ति, तत्तु शुभमस्ति। किन्तु अहं तद् रूप्यकम् अन्यत्र दत्वा किमपि अन्यत् अशुभं स्वीकर्तुमपि शक्नोमि। इत्युक्ते लक्ष्मीः
नाशः, लक्ष्मी निर्गच्छति, अलक्ष्मी आगच्छति। इत्युक्ते मम गृहे किमपि अलङ्कारार्थम् अहं 10 अथवा 20 वस्तूनि स्वीकरोमि एतत् धनं दत्त्वा इति यदि विचिन्तयामः, पुनः तानि अलङ्कारिकवस्तूनि मनोबलस्य वर्धनं न कारयन्ति, मनोबलं तत्र न्यूनं कारयन्ति चेत् ते तु शुभपदार्थाः इति नोच्यन्ते। अशुभम् इत्येव भवति खलु तेषाम् अशुभत्वम्, अशुभता एव भवति। तर्हि तर्हि शुभम् इत्युक्ते किम् उक्तवान् अहम्? मङ्गलं। मम मङ्गलं, तदेव मङ्गलं। शुभपदार्थः, आरोग्यं, धनं, तत्र धनस्य विषये उक्तवान्। अधुना धनम् अस्ति चेत् शुभम् अस्ति वा? तर्हि अशुभं भवति खलु धनं ये ये अर्जयन्ति तेषामपि। किन्तु धनं कुत्र, धनस्य नाशं कुर्वन्ति ते, कुत्र व्ययं कुर्वन्ति? तर्हि धनस्य तदपि शुभम् अस्ति। पुनः एवमेव अन्यत् शुभपदार्थाः किं सन्ति? वृष्टिः आगच्छति, शुभम् अस्ति, सम्यक्। किन्तु वृष्टिः अशुभमपि भवति खलु। वृष्टिः अशुभं न भवति, अतिवृष्टिः इति यदस्ति तत्र अशुभं भवति। अतिवृष्टिः भिन्नं, वृष्टिः भिन्नम्। अतः वृष्टिं विना किमपि न भवति, तर्हि शुभमस्ति। पुनः तत्र ओषधयः, अन्नं शुभमस्ति। अन्नं काले काले भोक्तुम् उत्तमम् अन्नम्, उत्तमम् आरोग्यप्रदम् अन्नं, रुचिकरं, रसयुक्तं, रसपूर्णं, क्षेमकरं, तादृशम् अन्नं शुभम् अस्ति। पुनः अन्यत् किम्? शुभपदार्थाः इत्युक्ते हिमालयः, हिमालयः एकः इत्युक्ते उत्तमपदार्थः अस्ति। समुद्रः, तस्यापि तत्रापि उत्तमपदार्थः अस्ति। पुनः अस्माकं शरीरे बहूनि कार्याणि प्रचलन्ति, सर्वं शुभदम् अस्ति, शुभम् एव अस्ति। इत्युक्ते किमपि अस्माकं लक्ष्यं प्राप्तुम् अथवा किमपि साधयितुं सहकारिणः सन्ति, ते अपि शुभपदार्थाः। गृहं शुभमस्ति, पुस्तकं शुभमस्ति, अथवा विद्या, गुरुः, एवमेव पश्यामः चेत् सर्वत्र शुभपदार्थाः सन्ति। शुभपदार्थानां मध्ये वयं शुभमेव प्राप्नुमः। अथवा वयम् अपराधिनः, पापिनः चेत् दण्डः शुभं वर्तते, दण्डशुभः, कष्टं शुभम् अस्ति। तत्र उच्यते खलु पूजायाः काले तत्र ज्ञानाय नमः, अज्ञानाय नमः, वैराग्याय नमः, अवैराग्याय नमः, ऐश्वर्याय नमः, अनैश्वर्याय नमः इत्येवम् ऐश्वर्य अनैश्वर्ययोः कृतेपि प्रणामः तत्र क्रियते, नमनं। ज्ञानाय अज्ञानाय अपि नमनं क्रियते, वैराग्याय अवैराग्याय अपि नमनं क्रियते। एवं परम्परा अस्ति। इत्युक्ते तत्र शुभम् इति अस्ति। तर्हि तत् प्रयच्छन्ति इति सुराः, तत् रान्ति, सुरान्ति इति सुराः। सु को, अच्छे को ले आते हैं, इसीलिए उनको सुराः कहा जाता है। तर्हि के रान्ति? तर्हि वृष्टिः आगच्छति, तत् कः राति? कः राति? एतत्तु सृष्टिव्यवस्था अस्ति। अस्तु, सृष्टिव्यवस्था केन कारणेन भवति? अस्तु, एवमेव एकं कारणम् अहं वदामि। भवान् एकं कारणं ज्ञातवान्, तर्हि अन्यदपि कारणमस्ति, तत् किमस्ति? अहं न जानामि इत्येव उत्तरम् आधुनिकविज्ञानमपि वदति। ये प्रामाणिकजनाः सन्ति ते वदन्ति
तदेव ज्ञानिनः किम् उक्तवन्तः, तस्य समग्रं स्वरूपं यदस्ति, वृष्टिः आगन्तुं यत् कारणमस्ति, तस्य यत् रूपं, तत्र तत्र किञ्चित् नाम, तत्र इन्द्रः इति। तस्य इन्द्रः इत्युक्ते अधिपतिः। तर्हि अग्निः इति वयं पश्यामः। अग्निः इत्युक्ते एषः अग्निः इति अस्माकं नेत्रबुद्धिशक्त्यनुगुणं यावत् दृश्यते तावदेव वयम् अग्निः इति चिन्तयामः। किन्तु सत्यं तु तावदेव न भवति। वयं तु अल्पदृष्टिवान् अहम् अस्मि। वयं तु अल्पदृष्टिवन्तः अस्मि। यथा तदेव अग्निः है रेजोल्यूशन कैमरा मध्ये अन्यथा आगच्छति, अथवा नोकिया फोन कीपैड फोन मध्ये अन्यथा आगच्छति। तर्हि किं सत्यम् इति पश्यामः चेत् है रेजोल्यूशन कैमरा वा भवतु, तत्र नोकिया कैमरा वा भवतु, तेषां सामर्थ्यानुगुणं तम् अग्निं पश्यन्ति, उस अग्नि को देखते हैं। तथैव एतस्य नेत्रस्य अथवा अस्माकम् इन्द्रियाणां सामर्थ्यम् एवं नास्ति। स्थूल इन्द्रियाणां, स्थूल इन्द्रियों का सूक्ष्म इन्द्रियाणाम् इत्युक्ते स्थूल इन्द्रियाणाम् आश्रयभूताः ये सन्ति अन्नमयकोशे, तेषां तु सामर्थ्यम् अत्यल्पमेव अस्ति। तदनुगुणं यत् पश्यन्ति तस्य अग्निः इति वदामः। किन्तु ज्ञानिनः ये शरीराभिमानं त्यक्त्वा येषां दृष्टिः अस्ति, ते वदन्ति अग्निः इत्युक्ते तस्य स्वरूपं विभिन्नमस्ति इति। ते यद् पश्यन्ति तत् अस्माकं भाषायां वक्तुं प्रयासं कुर्वन्ति। अस्माकं भाषायाम् इत्युक्ते वयम् अस्माकं दृष्टिः तु अल्पदृष्टिः अस्ति। तर्हि अल्पदृष्टिजनेभ्यः यथा वक्तव्यं तथा वदन्ति। किन्तु वस्तुतः अग्नितत्त्वम् अव्यक्तमेव, वायुतत्त्वम् अव्यक्तमेव, पृथ्वीतत्त्वम् अव्यक्तमेव। इत्युक्ते तत्र वक्तुं न शक्यते। तस्य दर्शनं स्वयं तत्र शरीराभिमानम् अथवा अल्पाभिमानं त्यक्त्वा समग्र दृष्टिः यदि आगच्छति, समग्रदृष्टिः तदा एव द्रष्टुं शक्यते। यथा एकं पदार्थम् अध्ययनं कर्तुं यथा किमपि एकं दुग्धेन दधि निर्मितं भवति, दधि विषये अध्ययनं समग्रदृष्टिः यदि प्राप्तव्यं, तर्हि कियन्ति उपकरणानि भवितुमर्हन्ति। अनन्त उपकरणानां प्रयोगेण अनन्तविषयाणां ज्ञानं कर्तुं शक्यते केवलं दध्नः विषये, दधि के बारे में। तर्हि अनन्त उपकरणानि इति यदि अनन्तम् इति एकम् इति चिन्तयामः चेत् तस्य ज्ञानमस्ति। किन्तु अहं दश उपकरणेन समग्रं दधिस्वरूपं जानामि इति चेत् नास्ति, इतोपि अवशिष्टं भवति। इतोपि अन्यदेकं यन्त्रम् अन्यदेकं प्रकाशयति। तर्हि तत्र एतत् लाघवम्, अस्माकं सामर्थ्यं बहु लघु अस्ति। सामर्थ्यस्य लाघवम् अस्ति इति कारणात् वयम् अग्निः भवतु, इन्द्रः भवतु, वायुः, यमः, निरृतिः, एवं देवताः येषां नाम उच्यते, पुनः ते येषां कथाः उच्यन्ते। पुनः इन्द्रस्य मानभङ्गः इति उच्यते, अथवा इन्द्राय द्रव्यसमर्पणं, यज्ञकरणम्, एवमेव बहवः विषयाः सन्ति। एते सर्वे बहुदेवता उपासकाः इत्येवं सर्वम्। इत्युक्ते मंगलं बहु अस्ति चेत् मंगलस्य कारणमपि बहु भवन्ति। मंगल बहुत सारे मंगल हो रहे हैं तो उनके कारण भी बहुत होंगे, तस्य कारणानि बहूनि भवन्ति। किन्तु भारतीय संस्कृतिः किम् उच्यते, सर्वत्र विद्यमान शक्तिः परमात्म शक्तिः, स एव एकशक्तिः इति उच्यते। तर्हि तदधीनं सर्वमेतत् इति उक्तमस्ति। तर्हि सुरेशः इत्युक्ते सुराणाम् ईशः।
तर्हि सुराः आत्मवन्तः सन्ति वा? परमात्मवन्तः सन्ति, परमात्मवान् अस्ति। परमात्म विना सुराः अपि न सुराः। परमात्मा के बिना सुर सु ये रांति ते न सुरांति। परमात्मा के बिना वो शुभ ला नहीं सकते हैं इति। तदेव रा शब्दः एव हिंदी भाषायां ला लाना रान्ति राना इति रा ला इति जातम् इति चिन्तयामि। यथा रा पुनः ला शब्दः बहु साम्यत्वम् अस्ति। इतोपि एकं धातुः वर्तते ला आदाने। ओ ला आदाने, ओ आदाने ला शब्दः इति अस्ति। सत्यम् इति रूपम्। तर्हि संस्कृतेऽपि ला इति अस्ति, लान्ति रान्ति इति। अस्तु, तदेव एवं स्वाभाविकतया एवं सम्यक् अस्ति संस्कृतमस्ति। तर्हि सुराः न सुराः परमात्मा विना, तर्हि सः सुरेशः इत्येवम् एतस्य शब्दस्य विषये चिन्तनम् अस्ति। तर्हि अद्य एकं नाम पर्याप्तम् इति चिन्तयामि। श्वः शरणम् इति विषये चर्चां कुर्मः। अन्ये अपि आगच्छन्ति। बहुदिनानन्तरम् अद्य क्रियमाणमस्ति इति कारणतः अधिकं मास्तु, एकं पर्याप्तं भवतु। भवती किमपि वक्तुम् इच्छति चेत् वदतु। अस्ति वा? नास्ति भवतु। अहं सम्यक् तु आसीत्। पुनः पुनः वदामि, सर्वथा अयोग्यः अस्मि, अज्ञानी अस्मि। यत्किमपि वदामि एतस्य आधारेण गुरुवचन स्मरणम् अथवा एतत् ग्रन्थ तत्र पठनम् अथवा यत्किमपि सामर्थ्यमस्ति तत्सर्वं तस्यैव परमात्मसामर्थ्येन अथवा गुरुसामर्थ्येन कथयन् अस्मि। तत्र दोषाः बहवः भवेयुः, तत्सर्वं मम अस्ति। भवन्ति, अवश्यं भवन्ति। अज्ञानेन किमपि वदामः अपूर्णमेव भवति तत्सर्वम्। तर्हि एतावदुक्त्वा अहं विरमामि। किमपि कः एतत् कुच्छ्वा कः अस्ति? नमस्ते एनके कुच्छ्वा, राम राम। बस तो आप मैसेज भेज दीजिए, मैं आपको रिप्लाई देता हूँ अभी। अधुना समापयामः चर्चाम्। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।